गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो अप्सुनाभं प्रतिष्ठितां वेद प्रत्येपतिष्ठति राजाधिराजाय प्रसख्य साधिनेः नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मध्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्य अनन्तरायाय सर्वस्तोमोतिराष्ट्रोत्तममर्भवति सर्वस्याप्यै सर्वस्य सिद्धि सर्वमेव तेन आप्नोति सर्वं जयति यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरीनस्य यः परः महेश्वरः तस्य आशिकाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म सचिवसारितेन्द्रस्तोषणः परमस्वराट् वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश रक्ष मां।